श्री विष्णु अमृत संजीवन स्तोत्रम् अथ परमहं वक्ष्ये मृत संजीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्य कष्टसाध्याश्च महारोगा भयंकरा शीघ्रं नश्यन्ति पठना दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टि ग्रहशत्रुजा प्रेतवेतालयक्ष्योथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गज विकाराणि विलीयन्तेश्च पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतं बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रादि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजम्भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् अथ परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्य कष्टसाध्याश्च महारोगा भयंकरा शीघ्रं नश्यन्ति पठना
दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टि ग्रहशत्रुजा प्रेतवेतालयक्ष्योथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गज विकाराणि विलीयन्तेश्य पाठतः सर्वोपद्रवनाशाय सर्वबाधा प्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजम्भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्य कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठना दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टि ग्रहशत्रुजा प्रेतवेतालयक्ष्योथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गज विकाराणि विलीयन्तेश्य पाठतः
सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्वहरणम् चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणम् भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजं भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्य कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठना दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टिग्रहशत्रुजा प्रेतवेतालयक्षोथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेश्च पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत्
स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रादि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजं भयं नश्ये तथा प्रेतादिजं भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृतवत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्या कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठना दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टिग्रहशत्रुजा प्रेतवेतालयक्षोथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेश्च पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु
पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजम्भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्य कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठनादस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टिग्रहशत्रुजा प्रेतवेतालयक्षोथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेश्च पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा
नरा नार्यस्य दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजं भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्या कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठनात् दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टिग्रहशत्रुजा प्रेतवेतालयक्षोथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेश्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रारि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ
सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति सर्वा बाधा प्रशाम्यति कुदृष्टिजम्भयं नश्ये तथा प्रेतादिजम्भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् अथा परमहं वक्ष्ये मृतसञ्जीवनं स्तवम् यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्या कष्टसाध्याश्च महारोगा भयङ्करा शीघ्रं नश्यन्ति पठना दस्यायुष्य प्रवर्धते साकिनी डाकिनी दोषा कुदृष्टि ग्रहशत्रुजा प्रेतवेतालयक्ष्योथा बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेश्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवर्धये चेतस् स्तोत्रं परममद्भुतम् बालग्रहाभिभूतानां बालानां सुखदायकम् सर्वारिष्टहरं चैतद् बलपुष्टिकरं परम् बालानां जीवनायेतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्त्वहरणं चिरञ्जीवित्वकारकम् महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वादिव्याधिहरणं भयग्नं मृतोत्ममम् अल्पमृत्युश्चापमृत्यु पाठादस्य प्रणश्यति जलाग्निविषशस्त्रादि नखिशृङ्गी भयं तथा गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदम् महारोगहरं निर्णामल्पमृत्युहरं परम् बाला वृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठा दस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् अयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्धं वा पठेदेतच्च भक्तितः कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधीः सर्वे रोगा विनश्यन्ति
सर्वा बाधा प्रशाम्यति कुदृष्टिजं भयं नश्ये तथा प्रेतादिजं भयम् मया कथितमेतत्ते मृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रम् मृत्वत्सत्त्वनाशनम् श्री अमृत संजीवन स्तोत्रम् श्री विष्णोर्पणमस्तु। ओम श्री विष्णवे नमः।